प्रमुञ्चधन्वनस्मभयोरात्मजोज्जाम् याष्टदेहत्रैकपराता भगवता अवतज्जहस्रगौ सहस्राक्षरगृहे निचैरसृजानां मुखाशगोदस्तिमना भव इत्यन्धनस्कपत्यनामृतयोपानवाकुम्भता अनेकं नस्येत अथो जयशस्त्रारेणस्पन्धेहितं नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय मृत्युञ्जयाय सर्वेश्वराय विराजमानाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्यदिशान्तपतये नमो नमः वृक्षेभ्यो हरिदेशेभ्यः पशूनां पतये नमो नमः स्वस्तिञ्जराय कृषेभ्येनां पतये नमो नमः बुद्धिजाय विजातनेन्दानां पतये नमो नमः हरिकेशाय पवित्रे पुष्टानां पतये नमो नमः भवस्य हेत्ये जगदां पतये नमो नमः रुद्राय तदाग्ने क्षेत्राणां पतये नमो नमः सूताय संजाजनानां पतये नमो नमः रोहिताय स्थपतये वृक्षाणां पतये नमो नमः मन्त्रदेवाय वृक्षाणां पतये नमो नमः भवन्तये पादस्कृताय औषधीनां पतये नमो नमः भुच्चैर्घोषाय प्रदजते प्रतीनां पतये नमो नमः कृष्णवीरा यथापते सत्त्वनां पतये नमः नमः सहमानाजनं जातनां जातनीनां पतये नमो नमः कृतभाजनशङ्कने स्त्रीणानां पतये नमो नमः शङ्कर विशुद्धिमते तस्कराणां पतये नमो नमः वञ्जते प्रपञ्चते साधूनां पतये नमो नमः निजर्वे परिचरायारण्यानां पतये नमो नमः स्मुकाभ्यो दिघाकोसभ्यो स्नदां पतये नमो नमः सुमभ्यो कन्दरद्धप्रग्रन्थानां पतये नमो नमः पुष्णेतने गिरिधराजवृक्षाणां पतये नमो नमः ईशमभ्यो तन्वामभ्यश्च वो नमो नमः आतन्धानेभ्यः प्रदग्धानेभ्यश्च वो नमो नमः आदित्यभ्यो निसृजभ्यश्च वो नमो नमः अस्यभ्यो विघ्नभ्यो